ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनम्। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनम्। देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्। देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनोरीक्ष्वा कवे ब्रवीत्। विवस्वन्मानवे प्राह मनोरीक्ष्वा कवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परमतप। सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगो प्रोक्तः पुरातनः। स एवायं मया तेद्य योगो प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यमह्यतदुत्तमम्। भक्तोऽसि मे सखा चेति रहस्यं ह्यतदुत्तमम्। अर्जुन उवाच अर्जुन उवाच अपरं भवतो जरमा परमजरमा विवस्वतः। अपरं भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परमतप। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नवेयात्मा भूतानामीश्वरोऽपि सन्। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्।
प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतम् परित्राणाय साधूनां विनाशाय च दुष्कृतम् धर्मं संस्थापनार्थाय सम्भवामि युगे युगे धर्म संस्थापनार्थाय सम्भवामि युगे युगे यन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः यन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागो भय क्रोध मर्मया मामुपाश्रिताः वीतराग भय क्रोध मन्मया मामुपाश्रितः वीतरागो भय क्रोध मर्मया मामुपाश्रिताः वीतराग भय क्रोध मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मदभावमागताः बहवो ज्ञानतपसा पूतमदिभावमागतः ये यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् ये यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् तस्य कर्तारमपि मं विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति
इमं योऽभिजानाति कर्मभिर्न स बध्यते इति मं योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पूर्वकर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बुद्धव्यं च विकर्मणः कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्म कृत् स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्म कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यानग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति यः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निरसेयतचेतत्मा त्यक्तसर्वपरिग्रहः निरसिर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते समः सिद्धावसिद्धौ च
कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रविलीयते यज्ञयाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविर् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मार्पणं ब्रह्म हविर् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति श्रोत्रादीनीन्द्रियाण्यने संयमाग्निषु जुह्वति शब्दादीनि विषयानन्य इन्द्रियाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते आत्मसंयमयोगाग्नौ युह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञा योगयज्ञस्तथा परे द्रव्ययज्ञस्तपोयज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च यतयः संसितव्रताः स्वाध्यायज्ञानयज्ञश्च यतयः संसितव्रताः औपनेयुहोति प्राणं प्राणिपानं तथा परे अपनेयुहति प्राणं प्राणिपानं तथा परे औपने जुहोति प्राणं प्राणिपानं तथा परे अपने जुहति प्राणं प्राणिपानं तथा परे प्राणापानो गतिरुद्ध्वा प्राणायामपरायणाः प्राणपानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः प्राणन् प्राणेषु जुह्वति अपरे नियताहारः
प्राणन् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञाख्यः पीतकल्मषाः सर्वेप्येते यज्ञविदो यज्ञाख्यपीतकल्मषः यज्ञशिष्टामृतो भुजो यज्ञशिष्टामृतभुजो यन्ति ब्रह्म सनातनम् यज्ञशिष्टामृतभुजो यन्ति ब्रह्म सनातनम् नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमा नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे कर्मजन् विद्धितं सर्वन् एवं ज्ञात्वा विमोक्ष्यसे श्रेयन् द्रव्यमयादजज्ञात् ज्ञानयज्ञः परं तव श्रेयन् द्रव्यमयादियज्ञात् ज्ञानयज्ञः परन्तप श्रेयन् द्रव्यमयादजज्ञात् ज्ञानयज्ञः परं तव श्रेयन् द्रव्यमयादियज्ञात् ज्ञानयज्ञः परन्तप सर्वकर्माखिलं पार्थ ज्ञाने परिसमाप्यते सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यद् ज्ञात्वा न पुनर्मोहो नैवं यास्यसि पाण्डव यद् ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव ब्रूजिनं सन्तरिष्यसि सर्वं ज्ञानप्लवेनैव ब्रूजिनं सन्तरिष्यसि यथैधंसि समेध्वर्गे भस्मसात् कुरुतेऽर्जुन यथैधंसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा
ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परमशान्तिम् अचिरेणाधिगच्छति ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्च्छिन्न संशयम् योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तमनकर्माणि निबध्नन्ति धनञ्जय आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् अज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः तस्माद् अज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्तैनं संशयमयोग मातिष्ठोत्तिष्ठ भारत छित्त्वैनं संशयं योग मा तिष्ठोत्तिष्ठ भारत ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः नाम चतुर्थोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णार्पणमस्तु।